ओम श्री गणेशाय नमः। ओम श्री वेदपुरुषाय नमः। अथ रुद्राष्टाध्यायी पाठः। षडङ्गन्यासः। ओम मनो ज्योतिर्जुखतामाजस्य बृहस्पतिर्यज्ञमिमं तनोत्वरिष्टं यज्ञगुंसामिमं दधातु विश्वे देवासैहमादयं तामों प्रतिष्ठ। ओम हृदयाय नमः। ओम अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखासम् जिह्वा इव प्रवयामुज्जिहानाः प्रभानवः स्रतेनाकमच्छ। ओम शिरसे स्वाहा। ओम मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं कविगुं सम्राजमतिथिं जनानाम् आसन्ना पात्रं जनयन्त देवाः। ओम शिखायै वषट्। ओम मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वर्यो वरुणस्ते कृणोतु जयं तन्त्वानुदेवा मदन्तु। ओम कवचाय हुम। ओम विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतश्पात संबाहुभ्यां धमति सम्पतत्रैर्द्यावा भूमि जनयं देव एकः। ओम नेत्रत्रयाय वौषठ। ओम मानस्तो केतनये मान आयुखिमानो गोखुमानो अश्वे खुरीरिखः मानो वीरानुद्रभामिनो वधीर्ह विखमन्तः शदमित्वा हवामहे। ओम अस्त्राय फट्। ध्यानम्। ओम ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलांगं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिं वशानं विश्वाद्यं विश्वबीजं निखिलभयहरं पंचवक्त्रं त्रिनेत्रम्। ओम श्री सांब सदाशिवाय नमः। अथ प्रथमोऽध्यायः। श्री गणेशाय नमः। हरिः ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहम जानि गर्भधमा त्वं जासि गर्भधम् गायत्री त्रिष्टुप् जगत्यनुष्टुप् पङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः संयन्तु त्वा द्विपदाजाश्च चतुष्पदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च सच्छन्दाः सूचिभिः संयन्तु त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारिखयः सप्तदेव्याः पूर्वे खां पन्थामनुदिश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदथे खुधीराः जदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुतचेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भविष्यत्परिग्रहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु
जस्मिन् ऋचः साम जजो गुंखि जस्मिन् प्रतिष्ठिता रथनाभाविवाराः जस्मिश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वान्निवजन्ननुख्याने नीयते भीषुभृवार्जिन इव हृत्प्रतिष्ठं यदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशेरेखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतस्पृत्वात्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो जदन्नेनातिरोहति एतावानस्य महिमातो ज्ञायास्य पुरुषः पादोष्य विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादूर्ध्व उदैत्पुरुषः पादोषेहा भवत् पुनः ततो विक्वं विक्रामत्सासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञात् सर्वभूतः संभृतं प्रेखदाज्यम् पशुंस्ताश्चक्रे वायव्या नारण्याग्राम्याश्च जे तस्माद्यज्ञात् सर्वभूतरिचः सामानि जग्गिरे छन्दा गुंसि जग्गिरे तस्माद्यजुस्तस्माद्दजायत तस्माद्दस्वा अजायन्त जे केचोभयादतः गावोह जग्गिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च जे यत्पुरुषं व्यदधुः कतिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरू तदस्य जद्वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंसिष्णोर्द्यौहौ समवर्तत पद्भ्यां भूमृदिशः श्रोत्रान्तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वशं तोष्यासीदाज्यं ग्रीष्म इध्मः शरद्धविः सप्तास्यासं परिधयस्त्रिः सप्तसमिधः कृताः देवा जदज्ञन्तन्वानान् अवधनन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विददद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णन्तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मणे रुचं ब्राह्मं जनयन्तु देवा अग्रे तदब्रुवन् जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे
श्रीष्यते लक्ष्मीश पत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यात्तम् इष्णन्निखाण मुम्म इखाण सर्वलोकम् इखाण हरिः ॐ आसुः सिसानो वृषभो न भीमो घनाघनः क्षोभणश्च रेखणीनां सङ्क्रन्दनो निमिष एकवीरः शतगुंसेना अजयत्साकमिन्द्रः सङ्क्रन्दनेनान्निमिषेण जिष्णुना जुत्कारेण दुश्चवनेन धृष्णुना तदिन्द्रेण जयततसहध्वं युधो नर इखुहस्तेन वृष्णा स इखुहस्तैः सनिखङ्गिभिर्वशी स गुंसिष्टा स युध इन्द्रो गणेन स गुंशिष्टजित्सो मपाबाहु सर्द्युग्रधन्वा प्रतिहिता भीरस्ता बृहस्पते परिदीया रथेन रक्षोहामित्रा अपबाधमानः प्रभञ्जत्सेनाः प्रमीणो युधा जयन्नस्माकमेद्यवितारथानां बलविज्ञायस्थवीरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्वासहोजा जैत्रमिन्द्ररथमातिष्ठगोवित गोत्रभिदङ्गोविदं वज्रबाहुं जयन्तमज्ञप्रेमिणन्तमोजसा इमगुंसजाता अनुवीरयध्वमिन्द्रगुंसखायो अनुसगुंग्रभद्भम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः दुश्चवनः प्रतनाखाडयुध्योऽस्माकगुंसेना अवतु प्रियुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा जज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्रम् इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुता गुंसर्द्वौग्रम् महामनसां भुवनच्यवानां घोघो देवानां जयतामुदस्थात् उद्धरेखयमघवन्नान् युधानुत्सत्त्वनां मामकानां मनागुंसि उद्वृत्तहं वाजिनान् वाजिनान्युद्रथानां जयतां जन्तुघोखाः अस्माकमिन्द्रः संवृते खुद्वजे स्वस्माकं जा इखवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तस्मा उदेवा अवताहवेखु अमीखाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यप्वे परेहि अभिप्रेहि निर्दह हृत्सु शोकैरन्धेनां मित्रास्तमसा सचन्ताम् अवसृष्टा परापत सर्वे ब्रह्म सगुंसिते गच्छा मित्रान् प्रपद्य स्वमामीखा कञ्चनोचिकः प्रेता जयता नर इन्द्रो वः सर्म गच्छतु उग्रावः सन्तु बाहवो नादृश्या यथा सथ असौ जासेना मरुतः परेखामभ्येतिन ओजसा स्पर्धमाना ताङ्गुहततमसा पव्रते न जथामि अन्यो अन्यन्न जानन् यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः सर्म गच्छतु विश्वाः सर्म गच्छतु मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजा मृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयं तन्त्वा नु देवा मदन्तु हरिः ॐ बिभ्राट् बृहत् पिबतु सौम्यं मध्वायुर्ददज्ञपता बविहृतम् वातजूतो जो अभिरक्षतित्मना प्रजाः पुपोखपुरुधा विराजति उद्युत्तं जातवेदशं देवं वहन्ति केतवः दृशे विश्वाय सूर्यम् जेनापावकक्षसा भुरण्यन्तं जना
अनु त्वं वरुण पश्यसि देव्या वध्वर्जु आगतगुं रथेन सूर्यत्वचा मध्वा यज्ञगुं समञ्जाते तं प्रज्ञथा यम्बेनश्चित्रं देवानाम् तं प्रज्ञथा पूर्वथा विश्वथे मथा ज्येष्ठतातिम्बरिः खदगुं स्वर्विदम् प्रतीचीनं व्रजनन्दोहसे धुनिमा सुञ्जयन्तमनुया सुवर्धसे अयम्बेनश्चोदयत्पुष्णिगर्भात् ज्योतिर्जरायुरजसो विमाने इममपागुं सङ्गमे सूर्यस्य शिशुन्न विप्रामतिभिरिहन्ति चित्रं देवानां मुदगादनीकं चक्षुरमित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्तु खश्च आन इडाभिर्विदधे खुषु षष्टि विश्वान्नरः सविता देव एतु अपि यथा जुवानो मत्स्यथानो विश्वं जगदभिपित्वे मनीखा जदद्दकच्च वृत्तहं नुदगा अभिसूर्य सर्वं तदिन्द्रते वसे तरणिर्विश्वदरे सतो ज्योतिष्कृतसि सूर्य विश्वमाभासि रोचनम् तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्विततगुं संजभार यद्वेदयुक्तहरितः सदस्ताद्दाद्रात्रिवासस्तनुते सीमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुतेद्यो रूपस्थे अनन्तमन्यद्रुसदस्य पाजः कृष्णमन्यधरितः संभरन्ति बडमहा असि सूर्यबलादित्यमहा असि महस्ते सतो महिमापनस्यते धा देव महा असि बट्सूर्यस्रवसा महा असि सत्रादेव महा असि मन्हादेवानाम सूर्यः पुरोहितो विभुज्योतिरदाभ्यम् श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागं नदीधिम् अद्या देवा उदिता सूर्यस्य निरगुंहसः प्रीता निरवद्यात् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उतद्यौहौ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृत्यन्मर्त्यं च हिरण्येन सविता रथेना देवो जातिभुवनानि पश्यन् हरिः ॐ ॐ भू ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामिकुं गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताङ्कुरुमा हि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिसाक्षात् यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अद्य वोचदधिवक्ता प्रथमो देव्योऽभिखक अहिश्च सर्वाञ्जं भयश्च सर्वाश्च जातु धान्यो धराचिः परासुव असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैन गुं रुद्रा अभितो दिक्षुश्रिताः सहस्रसो वैखा गुंहेड ईमहे असौ जो वसर्पति नीलग्रीवो बिलोहितः उतैनङ्गोपा अदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्ष्याय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोराज्ञोर्जाम् जास्यते हस्त इखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणवा उत
अनेसन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेत्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वं यक्ष्मया परिभुज परिते धन्मनो हेतिरस्मान् वृणुत्व विश्वतः अथौज इखुदिस्तवारे अस्मिन्निधेहितम् अवदत्य धनुष्टगुं सहस्राक्षसते खुदे निशीर्य सल्यानां मुखा शिवो नः शुमना भव नमस्त आयुधाय नातताय धिष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो बधिः पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तोकैतनयै मान आयुखिमानो गोकुमानो अस्वैकुरीरिखः मानो वीरानुद्रभामिनो बधिर्हविक्मन्तः शदमित्वा हवामहे नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय त्विखीमथे पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बब्लुसाय व्याधिने नानां पतये नमो नमो भवष्यहेत्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णाय तया धावते शत्वनां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इखुधिमते तस्कराणां पतये नमो नमः श्रिकायिभ्यो जिघागुंशद्भ्यो मुसृणतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नम उष्णीखिळे गिरिचराय कुलुञ्चानां पतये नमो नमः इखुमद्भ्यो धन्वायिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो सद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नमः आव्याधिनीभ्यो विविदन्तीभ्यश्च वो नमो नमः उग्णाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानीभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रिभ्यः संग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्टेभ्यश्च वो नमो नमः
स्वनिभ्यो मृगयुभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सितिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च सिपिविष्टाय च नमो मेदुष्टमाय चेखुमते च नमो हृष्वाय च वामनाय च नमो बृहते च बर्खीयसे च नमो वृद्ध्याय च सवृधे च नमो ज्ञाय च प्रथमाय च नमः आसवे चाजिराय च नमः शीघ्राय च शीभ्याय च नमः ऊर्म्याय चावस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भ्याय च नमो जघन्याय च बुध्न्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो याम्याय च क्षेम्याय च नमः श्लोक्याय चावसान्याय च नमः ऊर्वर्जाय च खल्याय च नमो वन्याय च कक्षाय च नमः स्रवाय च प्रतिस्रवाय च नमः आसुखेणाय चासुरथाय च नमः सूराय च बभेदिने च नमो विल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो कृष्णवे च प्रमृषाय च नमो निखङ्गिणे चेखुधिमते च नमस्तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कूल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय चावट्याय च नमो विघ्राय चातप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय चावर्ख्याय च नमो वात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरे बधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मयोद्भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कुल्याय च नमः सस्प्याय च फिन्याय च नमः शिकत्याय च प्रवाजाय च नमः किगुंसिलाय च क्षणाय च नमः कपर्दिने च पुलस्तये च नमः हिरण्याय च प्रपथ्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृदयाय च निवेख्याय च नमः काट्याय च गहुवरेष्ठाय च नमः शुष्क्याय च हरित्याय च नमः पागुंसभ्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुरुमाणाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमः एकुकृद्भ्यो धनुष्कृद्भ्यश्च वो नमो नमो वह किरिकेभ्यो देवानां गुंहृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नम आनिर्हतेभ्यः द्रापे अन्धसस्पदे दरिद्रनीललोहित आसां प्रजानां मेषां पशूनां मा भेर्माङ्रोन्मोचनः किञ्चनाममत इमा रुद्राय तव कपर्दिनेच्छयद्वीराय प्रभरां महेमतिः यथा समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवात्तनुः शिवा विश्वाः भेखजी शिवारुतस्य भेखजी तया नो मृडजीवसे
परिणो रुद्रस्य हेतृवृणुक्तु परित्वेकस्य दुर्मतिरघायोः अवस्थिरामगवद्वस्तनुखवीडवस्तोकायतनयाय मृड मीडुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वशान आचर पिनाकं बिभ्रदागहि विकिरद्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुंहेतयोऽन्यमस्मिन् निवपन्तु ताः सहस्राणि सहस्रो बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि असंख्याता सहस्राणि जैरुद्रा अधिभूम्यां ते खागुं सहस्रजो जने बधन्वानि तन्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवा अधि ते खागुं सहस्रजो जने बधन्वानि तन्मसि नीलग्रीवाः सितिकण्ठा दिवगुं रुद्रा उपसृताः ते खागुं सहस्रजो जने वधन्वानि तन्मसि नीलग्रीवाः सितिकण्ठाः सर्वा अधः क्षमाचराः ते खागुं सहस्रजो जने वधन्वानि तन्मसि जे वृक्षे कुसस्पिञ्जरा नीलग्रीवा विलोहिताः ते खागुं सहस्रजो जने बधन्वानि तन्मसि जे भूतानामधिपतयो विशिखासः कपर्दिनः ते खागुं सहस्रजो जने बधन्वानि तन्मसि ये पथां पथि रक्षय ऐलवृदा आयुर्युधः ते खागुं सहस्रजो जने बधन्वानि तन्मसि जे तीर्थानि प्रचरन्ति श्रिकाहस्तानि खङ्गिणः ते खागुं सहस्रजो जने बधन्वानि तन्मसि येन्नेखु विविधन्ति पात्रेखु पिबतो जनान् ते खागुं सहस्रजो जने बधन्वानि तन्मसि ज एतावन्तस्य भूयागुंसस्तदिशो रुद्रावितस्थिरे ते खागुं सहस्रजो जने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिविजेखाम्बरेखमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते चन्दिक्मोजश्च नो द्वेष्टितमेखाञ्जम्बे दध्मः नमोऽस्तु रुद्रेभ्यो जे अन्तरिक्षे जे खाम्वात इखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते चन्दिक्मोजश्च नो द्वेष्टितमे खाञ्जम्बे दध्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेखामन्नमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते चन्दिक्मोजश्च नो द्वेष्टितमे खाञ्जम्बे दध्मः ॐ स्वः ॐ भुवः ॐ भूः हरिः ॐ वयगुं सोमव्रते तव मनस्तनोको विभ्रतः प्रजावन्तः शचेमहि ये खत्ते रुद्रभागः सहस्रस्राम्बिकया तञ्जुखस्वस्वाहैखते रुद्रभागे आखुस्ते पशुः अवरुद्रमदीमहजवदेव त्र्यम्बकं जथानो वस्य संस्कृद्यथानः श्रेयशस्करद्यथानो व्यवसाययात् भेखजमसि भेखजङ्गवेश्वाय पुरुखाय भेखजं सुखं मेघाय मेष्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनान् दितो मुक्षीयमामुतः एतत्ये रुद्रावसन्तेन परो मूजवतोतिः अवतत धन्वापि नाकावशः कृत्तिवासा अहिगुंसन्नः शिवोतिः त्रायुखं जमदग्नेः कश्यपस्य त्रायुखं जद्देवे कुत्र्यायुखं तन्नो अस्तु त्रायुखं शिवो नामा शिश्वधितिस्ते पिता नमस्ते अस्तु मामा हि गुंसिः निवर्तयाम्यायुखे नाद्याय प्रजननाय राय स्पोखाय सुप्रजास्त्वाय सुवीर्याय
हरिः ॐ उग्रश्च भीमश्च ध्वान्तश्च धूनिश्च सा संवाश्चाभ्युग्वा च विक्षिपः स्वाहा अग्निगुं हृदये नासनिगुं हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवञ्जक्ना सर्वमतस्नाभ्यामीशानमन्युना महादेवमन्तः परिशब्देनोग्रं देवं वनिष्ठुना वसिष्ठहनुः सिंगिनिकोश्याभ्याम् उग्रं लोहितेन मित्रगुं सौर्वृत्तेन रुद्रं दौर्वृत्तेनेन्द्रं पक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भवस्य कण्ठ्यगुं रुद्रस्यान्तः पार्श्व्यमहादेवस्य जत्किच्चर्वस्य वनिष्ठुः पशुपतेः पुरी तत् लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्नावभ्यः स्वाहा स्तभ्यः स्वाहा स्तभ्यः स्वाहा मजभ्यः स्वाहा मजभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा वियासाय स्वाहोत्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निष्कृत्यै स्वाहा प्रायश्चित्यै स्वाहा बेखजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्याङ्गुं स्वाहा हरिः ॐ वाजश्च मे प्रसवश्च मे प्रयातिश्च मे प्रसीतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जदनेन कल्पन्ताम् प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च मे आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे जदनेन कल्पन्ताम् ओजश्च मे सहस्र मे आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थीनि च मे परोगुंखि च मे शरीराणि च मे आयुश्च मे जरा च मे जदनेन कल्पन्ताम् ज्येष्ठं च मे आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे वरखिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे जदनेन कल्पन्ताम् सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिख्यमाणं च मे सूक्तं च मे सुकृतं च मे जदनेन कल्पन्ताम् ऋतं च मे अमृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्तं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखा च मे सुदिनं च मे जदनेन कल्पन्ताम् जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संमिच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे क्षीरं च मे लयश्च मे जदनेन कल्पन्ताम् सञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगच्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे यशश्च
वित्तश्च मे जदनेन कल्पन्ताम् ऊर्क् च मे सूनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधुश्च मे सग्धिश्च मे शपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रञ्च मे औद्भिद्यं च मे जदनेन कल्पन्ताम् रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे पूर्णञ्च मे पूर्णतरञ्च मे कुयवञ्च मे छित्तञ्च मे नञ्च मे छुच्च मे जदनेन कल्पन्ताम् वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथ्यं च मरिद्धं च मरिद्धिश्च मे कृप्तञ्च मे कृप्तिश्च मे मतिश्च मे सुमतिश्च मे जदनेन कल्पन्ताम् व्रीहयश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे कल्वाश्च मे प्रियङ्गवश्च वेणवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जदनेन कल्पन्ताम् अस्माच्च मे मृत्तिकाच्च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे श्यामञ्च मे लोहञ्च मे शीसञ्च मे त्रपुच मे जदनेन कल्पन्ताम् अग्निश्च मे आपश्च मे विरुधश्च मे औषधयश्च मे कृष्टपच्याश्च मे कृष्टपच्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे जदनेन कल्पन्ताम् वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे एमश्च मे इत्या च मे गतिश्च मे जदनेन कल्पन्ताम् अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूखा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे जदनेन कल्पन्ताम् मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जदनेन कल्पन्ताम् पृथिवी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे समा च मे इन्द्रश्च मे नक्षत्राणि च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे जदनेन कल्पन्ताम् अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मे धीपतिश्च मे उपागुंसुश्च मे अन्तर्जामश्च मे ऐन्द्रवायवश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे जदनेन कल्पन्ताम् आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निष्कैवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पाक्नीवतश्च मे हार्योजनश्च मे जदनेन कल्पन्ताम् सृचश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे धिखवणे च मे पूतभृच्च मे आधवनीयश्च मे वेदिश्च मे बर्हिश्च मे बभ्रेथश्च मे स्वगाकारश्च मे जदनेन कल्पन्ताम् अग्निश्च मे घर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे गुलयः सक्करयो दिशश्च मे जदनेन कल्पन्ताम् वृतञ्च मरितवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वष्ठीभ्ये बृहद्रथन्तरे च मे जदनेन कल्पन्ताम् एका च मे तिस्रश्च मे तिस्रश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च मे एकादश च मे एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च मे एकविंशतिश्च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च
पंचविंशतिश्च मे पंचविगुंसतिश्च मे सप्तविगुंसतिश्च मे सप्तविगुंसतिश्च मे नवविगुंसतिश्च मे नवविगुंसतिश्च म एकत्रिगुंसश्च म एकत्रिगुंसश्च मे त्रयस्त्रिगुंसश्च मे जदनेन कल्पन्ताम् चतस्रश्च मे टौश्च मे टौश्च मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विगुंसतिश्च मे विगुंसतिश्च मे चतुर्विगुंसतिश्च मे चतुर्विगुंसतिश्च मे अष्टाविगुंसतिश्च मे अष्टाविगुंसतिश्च मे द्वात्रिगुंसच्च मे द्वात्रिगुंसच्च मे खत्रिगुंसच्च मे खत्रिगुंसच्च मे चत्वारिगुंसच्च मे चत्वारिगुंसच्च मे चतुश्चत्वारिगुंसच्च मे चतुश्चत्वारिगुंसच्च मे अष्टाचत्वारिगुंसच्च मे जदनेन कल्पन्ताम् त्रियविश्च मे त्रियवी च मे द्वितीयवाच्च मे द्वितीयोहि च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्साश्च मे तुर्जवाच्च मे तुर्जोहि च मे जदनेन कल्पन्ताम् पष्टवाच्च मे पष्टोहि च म उक्षा च मे बसा च म ऋषभश्च मे बेहश्च मे नड्वाश्च मे धेनुश्च मे जदनेन कल्पन्ताम् वाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा कृतवे स्वाहा वसवे स्वाहा हर्पतये स्वाहा हे मुग्धाय स्वाहा मुग्धाय वेनगुंसिनाय स्वाहा विनगुंसिन आन्त्यायनाय स्वाहान्त्याय भवनाय स्वाहा भुवनस्य पतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा इयन्तेराण्मित्रा यजन्ता सिजमन ऊर्जे त्वा वृष्टे त्वा प्रजानां त्वाधिपत्याय आयुर्जज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां गुंसोत्रं यज्ञेन कल्पतां वाग्यज्ञेन कल्पतां मनोयज्ञेन कल्पतां महात्मा यज्ञेन कल्पतां ब्रह्मा यज्ञेन कल्पतां ज्योतिर्यज्ञेन कल्पतां गुंस्वर्यज्ञेन कल्पतां पृष्ठं यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् स्तोमश्च जजुश्च ऋक्च साम च बृहच्च रथन्तरञ्च स्वर्देवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूम वेट् स्वाहा हरि ओम ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये शाम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुको हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कयानश्चित्र आभुवदूति सदा वृदः सखा कया सचिष्टया वृता कस्त्वा सत्यो मदा नाम गुंहिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभिखुणः सखीनामविता चरित्रिणां सतं भवास्योतिभिः कया त्वन्न ऊत्याभिवृन्दसे वृखन्न कया स्तोत्रिभ्य आभर इंद्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः सन्वरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवता गुं सन्नस्तपतु सूर्यः सन्नः कनिकृतदेवः पर्जन्यो अभिवरेखतु अहानि सम्भवन्तु नः सगुं रात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रा वरुणारातहव्या सन्न इन्द्रा पूखणा वाजसातौ शमिन्द्रा सोमा सुविताय संजोः सन्नो देवी रविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः शोना पृथ्वीनो भवानिक्षरान्निवेशनि यच्छानः सर्म सप्रथाः आपो हिष्टामयो भुवस्तान ऊर्जे दधातनः महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उसतीरिव मातर तस्मा अरङ्गमामवोजस्य छयाय जिन्वत आपो जनजथाचनः यौहौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि
धृते दृगुंहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्ष्यन्तां मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्ष्ये मित्रस्य चक्षुषा समीक्ष्यामहे धृते दृगुंहमां जोक्ते सन्दृशजीव्या संयोक्ते सन्दृशजीव्यासं नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्म्यभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आप औषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जो अस्मान् द्वेष्टियञ्च वयं द्विक्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम सरदः शतं जीवेम सरदः शतगुं शृणुयाम सरदः शतं पब्रवाम सरदः शतमदीनाः श्याम सरदः शतं भूयश्च सरदः शतात् हरिः ओम स्वस्ति न इंद्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पय ओषधीकुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ओम विष्णोरराटमशि विष्णोः स्नप्थेस्तो विष्णोः शूरसि विष्णो ध्रुवोषि वैष्णववशि विष्णवे त्वा ओम अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वसवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवष्यमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम् ओम शिवो नामासि सुवधिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्त्ययाम्यायुखे नात्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय ओम विश्वानि देव सवितर्दुरितानि पराशुभ यद्भद्रं तन्नयाशुभ ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ओम सर्वेखां वा एकवेदानां गुंग्रसो यत्साम सर्वेखां मे वैनमेतद्वेदानां गुंग्रसेनाभिखिञ्चति ओम शान्तिः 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 सुशान्तिर्भवतु सर्वा अरिष्ट सुशान्तिर्भवतु।